ॐ महेश्वर्यै नमः ॐ महादेव्यै नमः ॐ जयन्त्यै नमः ॐ सर्वमङ्गलायै नमः ॐ लज्जाय नमः ॐ भगवत्यै नमः ॐ वन्द्याय नमः ॐ भवान्यै नमः ॐ पापनासिन्यै नमः ॐ चण्डिकायै नमः ॐ कालरात्रे नमः ॐ भद्रकाल्यै नमः ओम अपराजिताय नम ओम महाविद्याय नम ओम महामेधाई नम ओम महामायाय नम ओम महाबलाय नम ओम कायन्य नम ओम जयाय नम ओम दुर्गाय नम ओम मंदार वनवासी नम ओं आर्याय नम ओं गिरीसुताय नम ॐ धात्र्ये नमः ॐ महिषासुरघातिन्यै नमः ॐ सिद्धिये नमः ॐ बुद्धिदायै नमः ॐ नित्यायै नमः ॐ वरदायै नमः ॐ वरवर्णिन्यै नमः ॐ अम्बिकायै नमः ॐ सुखदायै नमः ॐ सौम्याय नमः ॐ जगन्मात्रे नमः ॐ शिप्रियाय नमः ॐ भक्तसन्तापसंहर्ये नमः ॐ सर्वकामप्रपूरिण्यै नमः ॐ जगत्कर्त्यै नमः ॐ जगद्धात्र्ये नमः ॐ जगत्पालनतत्पराय नमः ॐ अव्यक्तायै नमः ॐ व्यक्तरूपायै नमः ॐ भीमायै नमः ॐ त्रिपुरसुन्दर्यै नमः ॐ अपर्णाय नमः ॐ ललितायै नमः ॐ विद्याय नमः ॐ पूर्णचन्द्रनिभाननायै नमः ॐ चामुण्डायै नमः ॐ चतुरायै नमः ॐ चन्द्रायै नमः ॐ गुणत्रयविभागिन्यै नमः ॐ हेरम्भजरण्यै नमः ॐ काळ्यै नमः ॐ त्रिगुणायै नमः ॐ यशोधराय नमः ॐ ఓం ఉమాయ నమ కలసహస్థాయి నమ దైత్యదర్పణీషూ నమ్ ఓం బుద్ధ్యై నమ్ ఓం కాంత్యై నమ్మ ఓ క్షమాయ నో శాంత్యై నమ పుష్యై నమ తుష్ట్యై నమ ధృత్యై నమ్మ ఓం మధ్యమం వరాయుధరాయన ॐ धीराय नमः ॐ गौर्यै नमः ॐ शाङ्क ॐ शाकम्भर्यै नमः ॐ शिवायै नमः ॐ अष्टसिद्धिप्रदायै नमः ॐ वामायै नमः शिव वामाङ्गवासिन्यै नमः ॐ शि वामाङ्गवासिन्यै नमः ॐ धर्मदायै नमः ॐ धनदायै नमः ॐ श्रीदायै नमः ॐ कामदायै नमः ॐ मोक्षदायै नमः ॐ अपरायै नमः ॐ चित्स्वरूपायै नमः ॐ चिदानन्दाय नमः ॐ जयश्रिय नमः ॐ जयदायिन्यै नमः ॐ सर्वमङ्गलमाङ्गल्यै नमः ॐ जगत्रयहितैषषिन्यै नमः ॐ सर्वमङ्गलमाङ्गल्याय नमः ॐ जगत्रयहितेशिन्यै नमः ॐ सर्वाण्यै नमः ॐ पार्वत्यै नमः ॐ धन्याय नमः ॐ स्कन्दमात्रे नमः ॐ अखिलेश्वर्यै नमः ॐ प्रसन्नार्तिहराय नमः ॐ देव्यै नमः ॐ सुभगायै नमः ॐ um, कामरूपिण्यै yup. नमः ॐ निराकारायै नमः ॐ साकारायै नमः ॐ महाकाल्यै नमः ॐ सुरेश्वर्यै नमः ॐ सर्वायै नमः ॐ श्रद्धायै नमः ॐ ध्रुवायै नमः ॐ कृत्यायै नमः रुडान्यै नमः ॐ भक्तवत्सलायै नमः ॐ सर्वशक्तिसमायुक्तायै नमः ॐ शरण्यायै नमः ॐ सत्यकामदायै नमो नमः